श्रीसुब्रह्मण्य अष्टोत्तरशतनामावळी ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुखाय नमः ॐ बालनेत्रसुताय नमः ॐ प्रभावे नमः ॐ पिङ्गळाय नमः ॐ कृतिकासोनवे नमः ॐ सिकिवहाय नमः ॐ द्विनद्भुजाय नमः ॐ द्विषन्नेत्राय नमः ॐ शक्तिधराय नमः ॐ पिशिताशप्रभाञ्जनाय नमः ॐ तारकासुरसंहार्दय नमः ॐ रक्षोबलविमर्दनाय नमः ॐ मत्थाय नमः ॐ प्रमुत्ताय नमः ॐ उन्मत्ताय नमः ॐ सुरसैन्यसुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्रज्ञाय नमः ॐ कृपाळवे नमः ॐ भक्तवत्सलाय नमः ॐ उमासुताय नमः ॐ शक्तिधराय नमः कुमाराय नमः ॐ क्रौञ्चदराणाय नमः ॐ सेनानिये नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शकरात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गुणस्वामीने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्त्यै नमः ॐ अक्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुताय नमः ॐ सरोद्बथाय नमः ॐ अहोताय नमः ॐ ॐ पावाकत्मजाय नमः ॐ जृम्बाय नमः ॐ प्रजृम्बाय नमः ॐ उज्जृम्बाय नमः ॐ कमलासने संस्तुताय नमः ॐ एकवर्णाय नमः ॐ द्विवर्णाय नमः ॐ त्रिवर्णाय नमः ॐ सुममनोहराय नमः ॐ चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ॐ आहार्पतये नमः ॐ अग्निगर्भाय नमः ॐ शमिगर्भाय नमः ॐ विश्वरतस्ये नमः ॐ सुराग्निये नमः ॐ हरिद्वर्णाय नमः ॐ शुभकराय नमः ॐ वटवे नमः ॐ वटवेशभृते नमः ॐ पूषाय नमः ॐ गिये नमः ॐ गहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलादराय नमः ॐ मयादराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ शङ्करात्मजाय नमः ॐ विश्वयोनिये नमः ॐ अमेयात्म नमः ॐ तेजोनिधये नमः ॐ अनामयाय नमः ॐ परमेष्टिने नमः ॐ परब्रह्माय नमः ॐ वेदगर्भाय नमः ॐ विराट्सुताय नमः ॐ पुळिन्दकन्यार्वताय नमः ॐ महासारस्वतावृताय नमः ॐ अश्रित किलादात्रे नमः ॐ चोराग्नाय नमः ॐ रोगनाशनाय नमः ॐ अनन्तमूर्ताय नमः ॐ आनन्दाय नमः ॐ शिकिण्डिकृतकेतकाय नमः ॐ ढाय नमः ॐ परमडंय नमः ॐ महाडम्बाय नमः ॐ परमडम्बाय नमः ॐ महाडम्बाय नमः ॐ कृशाकपाय नमः ॐ प्राणायामपरायणाय नमः ॐ विरुद्धहर्त्रे नमः ॐ वीराग्नाय नमः ॐ रक्तस्याय नमः ॐ श्यामकन्दराय नमः ॐ सुब्रह्मण्याय नमः ॐ गुहाय नमः ॐ प्रीताय नमः ॐ ब्राह्मण्याय नमः ॐ ब्राह्मणप्रियाय नमः ॐ वेदवेद्याय नमः ॐ ॐ अक्षयफलधाय नमः ॐ वल्लिदेवसेनसमेतश्री सुब्रह्मण्यस्वामिने नमः इति श्रीसुब्रह्मण्यस्वामी अष्टोत्तरशतनामावली समाप्तम्